असमे रुद्रामे हना पर्वतासु वृद्रहत्ये भरहूतौ सजोघाः जाः शगुंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा असमां अवन्तु देवाः मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ चरण कमलेभ्यो नमः। सायं पूजनार्थे चन्दनं त्वाङ्गन्धर्वा अघनौस्त्वा मिन्द्रस्त्वां बृहस्पतिः त्वामोघधेषु